नारायणः परो व्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। अशुद्धजगदाधार निरूपणे पौरुषचक्रं व्याख्यायते। आधार कथित शुद्ध शुद्धा सा येन धार्यते भूतिर्व्यूहादिरूपेण या सा देवी प्रवर्तते। आधार कथितः जो प्राक्तने अध्याय पुमाद्यवनिपर्यन्ताः पुरुषम् आरभ्य पृथ्वीपर्यन्तं यथा शुद्धेतरात्मिका सा येन धार्यते चक्रं तत्सङ्कल्पमयं शृणु त्रियरं तत् पौरुषं चक्रं पुरुषो येन धार्यते। पुरा त्रियर चक्रस्य व्याख्या आसीत्। त्रियरः आसीत् उदयचक्रः। त्रियरः उदयचक्रम् आसीत्। उदयचक्रे तद्विज्ञान त्रितयात्मकं ससंकर्षण संकल्पो ज्ञानकामैः निषेव्य ज्ञानिनः जिज्ञासुभिः त्रियरं चक्रम् आराध्यते। अत्र पुवाद्यवनिपर्यन्ता यथा शुद्धेतरात्मिका शुद्धेतरः जगदाधारः संकल्पमयः त्रियरं तत् पौरुषं चक्रं येन पुरुषो येन धार्यते। यः तत्र पौरुषं पुरुषपर्यन्तं पुरुषतत्त्वपर्यन्तं पुरुषः तेन त्रियरचक्रेण धार्यते। अग्रे शक्त्यादिचक्राणि पठ्यताम्। त्यरं तत् पौरुषं चक्रं पुरुषो येन धार्यते चक्रं त्रिंशदरं प्रोक्तं शक्तिस्ता येन धार्यते तादृशं नैयतं चक्रं नियतिर्येन धार्यते षडरं कालचक्रं तत् सकालो येन धार्यते सत्त्वं रजस्तमश्चैव धार्यन्ते यैर्महामुने तानि त्वाचक्राणि चक्रमेकादशारन्तु बुद्धिः सा येन धार्यते अष्टारन्तन्महाचक्रमहाङ्कारस्य धारकम् एकारं वैयतं चक्रं जरं तद्वायुधारकं जरं तैजसमाख्यातमाप्यं चतुररं मुने पंचारं पार्थिवं चक्रं पृथिवी येन धार्यते गुणचक्राण्यरैः सर्वाण्यङ्कितानि त्रिभिस्त्रिभिः एकादशविधं चक्रम् ऐन्द्रियं द्वियुगारकम् इयमाधारशक्तिस्ते प्रोक्ता प्रातिस्विकी मुने। शक्त्यादिचक्राणि चक्रं त्रिंशदरं प्रोक्तं शक्तिः सा येन धार्यते। अस्य पूर्वं यत् प्रोक्तं शुद्धेतरात्मिका पृथिवीमारभ्य पुरुषमारभ्य अवनिपर्यन्तं यत् त्रियरं चक्रं भवति तेन पुरुषः धार्यते। पुरुषः येन धार्यते। इदानीं शक्तिः त्रिंशद अरयुतेन चक्रेण धार्यते। अरम् इति स्पष्टं? स्पष्टं। रतनाभाविवाराः रतनाभौ इव अराः त्रिंशदरं चक्रं भवति तेन शक्तिः धार्यते। तादृशं नय्यतं चक्रं नियतिर्येन धार्यते। अस्य नियतिचक्रम् इति अपि नाम भवति। षडरं कालचक्रं च तत्कालो येन धार्यते। अत्र नियतिः और काल इति शैवागमानां पारिभाषिकम् अत्र यथावत् आसादितम्। षडरं कालचक्रं तत् सकालो येन धार्यते। त्रिंशदरः तस्मिन् षडरं कालचक्रं पुरास्य व्याख्या जाता। षडरं ऋतुचक्रम् इत्यपि प्रोक्तम्। ऋतुचक्रं
सत्वं रजस्तमश्चैव धार्यन्ते यैर्महामुने तानि त्वाधारचक्राणि त्र्यरारेणि विदुर्बुधाः। तदनन्तरं त्रियरात्मकं त्रिगुणात्मकं चक्रं चक्रमेकादशारं तु बुद्धिः सा येन धार्यते। बुद्धिचक्रं स एकादशार युतं चक्रं बुद्धिं धारयति। बुद्धितत्त्वं बुद्धिं वा धारयति। अष्टारं तन्महाचक्रम् अहङ्कारस्य धारकम्। एकादशारं बुद्धिं धारयति। अष्टारं चक्रम् अष्टादशारं अष्टारचक्रम् अहङ्कारस्य अहङ्कारं धारयति। एकारं वियत् चक्रं द्व्यरम् एकारं तस्मिन् एकैवरा भवति। एकारा तु एकारचक्रं नाम ये वर्तुले यत् एका एव रेखा भवति। एकारं चक्रं वय्यतं चक्रम् आकाशम्। एकारं वय्यतं चक्रं कथं? यतोहि शब्दैः गुण आकाशः। आकाशस्य एक एव गुणः भवति। शब्दैः गुणवाकाशः वायुः द्विगुणात्मकः भवति। अतः एव द्व्यरं चक्रं वायोः धारकं चक्रं द्व्यरं भवति। त्रियरं तैजसम् आख्यातम्। अग्निः त्रिगुणात्मिका वह्निर्भवति, अतः त्रियरम्। आप्यं चतुररं मुने शब्दस्पर्श रूप रसगन्धा रसाः शब्दस्पर्श रूप रसाः अपां गुणाः भवन्ति। तो तद्वायु तत् आप्यं चतुररं मुने पंचारं पार्थिव पंचगुणवती मही शब्दस्पर्श रूप रस गंध इति पंचगुणवती मही पंचारेण चक्रेण धार्यते। ते अष्टारे गुणचक्राणि अरैः सर्वाणि अंकितानि स्त्रिभिः एकादशविधं चक्रम् ऐन्द्रियं द्वियोगारकम्। गुणचक्राणि त्रिभिः पुरा प्रोक्तं। त्रिभिः गुणचक्राणि अरैः त्रिभिः अरैः प्रोक्तानि अंकितानि। एकादशविधं चक्रम् ऐन्द्रियं द्वियुगारकम्। द्वियुगारकं युग अत्र द्वियुगारकं भवति कति? एकादशविधं चक्रम् ऐन्द्रियं द्वियुगारकम्। अस्य हिंदी किमस्ति? इंद्रियों को धारण करने वाला चक्र 11 प्रकार का है, जिसमें दो जोड़े अरे लगे हुए हैं। द्वियुगारकम्। एकादश विधम नाम दश ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि आरभ्य दश मनोपेतम मनसा सह भवति एकादशः। यमाधार शक्तिस्ते प्रोक्ता प्रातिस्विकी मुने। वेदावता प्रातिस्विकी प्रति गुण प्रति तत्र शक्तिः शक्तिमारभ्य शक्तिः नियतिः कालः गुणत्रयं तदनन्तरं बुद्धिः एकादशारं बुद्धिः अष्टारम् अहङ्कारः एकारम् एक द्वि त्रि चतुः पञ्च इति क्रमेण पृथिवी तेज वायु आकाशानां वायु आकाश वायुः अग्निः जल पृथिवीनां तदनन्तरं मनम् आहत्य एकादशम् इन्द्रियचक्राणि प्रतिस्विकं तत् मया प्रोक्तम् इति कथयति भगवान् हयग्रीवः। इदानीं महाविभूतिचक्रं ये शुद्धेतर आधार वर्णनम्। शुद्धेतर जगदाधार अशुद्ध जगदाधार महाविभूति चक्रम एकधारं महच्चक्रं महाभूतिकरं शृणु महाकेतुपटी यद्वत् वितता व्योम्नि धार्यते अनिशं पावमानेन वै मुने संकर्षणादिभूम्यन्त विष्णुशक्तिमयी तथा निरालंबे पटे भूतिः संकल्पेनैव धार्यते तत्संकल्पमयं चक्रम अनन्तारं महामुने
दिव्यम एकधारं महच्चक्रं महाभूतिकरं शृणु महाभूतिकरं महावैभवक वैभवदायकं यत् चक्रं भवति एकधारम् एकधरं वा यत् एक एक एव यस्य आधारः तत् अन्योन्याधे आधाराधेय तारतम्यं विना महाकेतुपटी यद्वद् वितता व्योम्नि धार्यते। तो यद्वत् महाकेतुपटिः ध्वजः ध्वजस्तंभ संलग्ना ये केतुपटी तत्र वस्त्रं वितता व्योम्नि आकाशे यद्वत् धार्यते आकाशे वायुना धार्यते तद्वद् एकाधारम् एक एव तत्र दण्ड यथा दृष्टान्ते दार्ष्टान्ते दण्डः तस्मात् एक एव चक्रं दण्डस्थानीय एकचक्रं भवति तद्वत् दृष्टान्ते एक दंड स्तंभ दंड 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 रूपी चक्रम एक अरम और एकाधारम तस्मात् महाकेतुपटी महाध्वज पताका तस्मात् पताका व्योम्नि धार्यते दोधूयमानाः उपलभ्यते अनिशं पवमानेन वै मुने संकर्षणादि भूम्यन्ता विष्णुशक्ति मयि तथा यथा महाकेतुपटी व्योम्नि धार्यते वितता अनिशं पवमानेन पवनेन पवमानेन वायुना आकाशे धार्यते यदि आकाशे उपरि यत् ध्वज गोपुरास् उपरि यत् तोरणं भवति तद् कदाचित् अपि लम्बायमानः न भवति भवति वा गोपुरादौ ध्वजे कलश यत् भवति पताका इति नामधेयः ध्वजा तत् तदानीमपि लम्बायमाना न भवति सदैव दोधूयमाना भवति कथं भवति यतोहि पावमानेन पवनेन धार्यते तद्वत् संकर्षणम् आरभ्य भूमिपर्यन्तं विष्णुशक्तिमयी सर्वं यत् ये चक्रं भगवतः निरालम्बे पटे भूतिः संकल्पे नैव धार्यते तो आलम्बनं विना अपि तत् केवलं संकल्पबलेनैव धार्यते यथा वायुना महाकेतुपटी धार्यते तद्वत् संकर्षणादि भूम्यन्ता विष्णुशक्तिमयी निरालम्बपटे संकल्पेनैव अर्थात संकल्पः विष्णोः ब्रह्मणः परब्रह्मणः नारायणाभिधस्य विष्णो नारायणाभिधः विष्णोः संकल्प एव किं भवति सुदर्शनं तत्संकल्पमयं चक्रम अनंतारं महामुने तो एतावता एकारं द्वारं त्र्यं चतुरं पंचारं एकादशारं एकादशारा बुद्धिर्भवति अष्टारम अहंकारः तदनन्तरं 1 2 3 4 5 और एकादशा अरयुक्तं चक्रं यत् प्रोक्तं तत् भवति प्रातिस्विकं ये आधार शक्ति संबंधी चक्रम ईदृशं यद् शक्तिं संकर्षणादि भूम्यन्तं यत् चक्रं भवति तद् भवति अनन्तारम् तस्य अराणां संख्या न विद्यते एकस्मिन् तन्त्रे दिवाकर जी एकस्मिन् तन्त्रे जी स्वामी सुदर्शनस्य बहिः अहर्गणाः भवन्ति सुदर्शनचक्रस्य एकस्मिन् ध्याने बहिः अहर्गणाः भवन्ति तस्य अभ्यन्तरे भवन्ति 12 मासाः तदनन्तरं 6 ऋतवः तदनन्तरं त्रिसन्ध्या तस्य मध्ये भवति सहस्रार चक्रं नाम ये सुदर्शन अत्र अनन्तारं तस्य अराणां संख्या तत्र न विद्यते दिव्यं महाविभूत्याख्यं अवांग मनसलंघितम अप्रमेयमनाद्यंतम भावाभावस्वलक्षणम यदि अनंतो ही नाम बुद्ध्याद्यतीतः अनंत यस्य गणना न भवन्ति तस्यैव अनंत इति गणनायाः अन्तं यस्य न विद्यते तदनन्तम् दिव्यं महाविभूताख्यम अवांग मनसलंघितम अप्रमेयमनाद्यंतम भावाभावस्वलक्षणम अप्रमेयं प्रमाणाभावात् अनाद्यन्तम् आदि अंतरहितं
भावाभाव स्वलक्षणं भावेपि अभावेपि तस्य स्वलक्षणे स्थितः अर्थात तस्य तटस्थ यद्वा स्वरूपलक्षणया तस्य निरूपणं न भवितुं शक्नोति। अनन्तारम् अपर्यन्तं पर्यन्तकुलसङ्कुलम् अनन्तारम् अपर्यन्तं यस्य परितः अन्तः न विद्यते सपर्यन्तं पर्यन्तकुलसङ्कुलं पर्यन्तानां यत् येषाम् अन्तं भवति तेषां सङ्कुलं तेषां कुलानां व्यूहानां सङ्कुलम् अर्थात् तत्र आधारभूमिः तस्य अधिष्ठातत्वं शान्तस्य अधिष्ठानम् और स्वतः यस्य संख्या न विद्यते अनन्तारम् अपर्यन्तं यस्य समाप्तिः न भवति अन्तपर्यन्तं ब्रह्माण्डकोटिकोट्यौघ कोट्यर्बुद विभावितं महाभूत सहस्रौघ विभावनं ज्योतिरिङ्गण सच्छायेरिन्द्रियै कोटिकोटिशः अंकितं क्षुद्र मेघाभै ब्रह्माण्डैरनुचिन्त्रितं महाभूतमपि मयि वेस्तु क्वचित् अद्भिरिवाततं। तो तत् सहस्र अनन्तारं कीदृशं वर्तते अनन्तारचक्रं ये अनन्तारम् अपर्यन्तं यस्य पर्यन्तं न विद्यते अन्तः सीमा नास्ति ब्रह्माण्ड कोटिकोट्यौघ कोट्यर्बुद विभासितम् अत्र पाठभेदः समीचीनं प्रतीयते। कोटि ब्रह्माण्डानाम् औघः समूहः तेषामपि कोटिः तेषां कोटीनाम् अर्बुद विभासितं तस्मिन् सहस्रारे ये अनंत कोटि ब्रह्माण्डाः यतो हि अनन्तस्य कोटयः न सन्ति तो अतएव प्रोक्तं पुरा अनन्तारम् अपर्यन्तम् अनन्तम् अनन्तारम् अपर्यन्तं पर्यन्तकुलसङ्कुलं। तो कदाचित् ये पर्यन्त शान्तानां प्रतियोगित्वेन अनन्तारे शान्तं नाम न विद्यते किमपि तन्नै पर्यन्तकुलस्य सङ्कुलं पर्यन्तकुलानां शान्तानां कुलानां यत्र आधारः भवति यत्र यस्मिन् कुलानि यत्र आधीयन्ते ब्रह्माण्ड कोटिकोट्यौघ कोट्यर्बुद विभासितं कोटि ब्रह्माण्डानां कोटीनां यत् औघः समूहः तेषाम् अपि कोटयः तादृशानां कोटीनाम् अर्बुदकोटीनां विभासितं तासां प्रकाशकत्वम् अर्थात ये अत्र गणनाद्यतीतत्वविपेक्षया एवं प्रोक्तम्। वस्तुतस्तु ये कोट्यौघ कोटि अर्बुद इत्यादिभिः अपि अत्र अस्य सम्यक् निरूपणं न शक्यते। महाभूत सहस्रौघ विभावनं महाभूतानाम् अत्र महाभूत सहस्रौघ महाभूत इति पदेन पंचानां ग्रहणं भवति कथं पंचानां तो तत्र पंचानां यदि ग्रहणं भवति तो पंचानां यावत् गुणितं स्यात् तस्यापि शान्तत्वं तत्रापि शान्तत्वं भवति। अतएव पाठभेदे बी इति पाण्डुलिप्यां यत् महासहस्रकोट्यौघ यद् लिखितं तत् समीचीनं प्रतीयते। महासहस्र सहस्रं सहस्रगुणितं सहस्रं महासहस्र सहस्रौघ तस्यापि सहस्रधा इति समूहः कृत्वा सहस्रौघ विभावनं सहस्रशः कृत्वा तस्य विभावनं वा ज्योतिरिङ्गण सच्छायैरिन्द्रियै कोटिकोटिशः ये पंचदशमः हिन्द्यां किं लिखितम् अस्य अर्थः हिन्द्यां किमस्ति महाभूतों के हजारों समूह तथा उन हजार समूहों के भी हजारों को अपनी ज्योतिरूप इंद्रियों से करोड़ों उसके भी करोड़ों को वह विभावित प्रकाशित करता है। विभावनं प्रकाशनं विभासितं
अंकितं क्षुद्रमेघाभैः ब्रह्माण्डैरनुचिन्तित अनुचित्रितम्। यदा क्षुद्रमेघं मेघानां समूहा भवन्ति आकाशे, निर्मले आकाशे, तद्वत् क्षुद्रमेघाभैः क्षुद्रमेघसदृशं ब्रह्माण्डैः अनुचित्रितं महाभूतमयीभिस्तु क्वचिद् अदिभिरिवात विप्रोढभिरि इव वर्षाणां विततं वैष्णवं पदं महाभूतै। अत्र महाभूतै एव अस्य अग्रिमात् संगतिः सम्यक् लगति। महाभूतैः कचिद्दीप्तं ज्योतिर्भिरयुतायुतैः बीजितं भूतपवनैर्व्यजनोत्थैरिव इव क्वचित् क्षुद्रावकाशसङ्काशैराकाशैः छिद्रितं विविधाकारैः अहङ्कारैः अहङ्कृतम्। एतावता ये पंचभूत इति क्रमेण पृथिव्यादिक्रमेण अस्य अनन्ते सान्ति यत् प्रोक्तं पर्यन्तकुलसङ्कुलं तत् पर्यन्तकुलस्य सङ्कुलम् अनन्ते कथं स्थितम् इति अस्य व्याख्या भवति। अंकित महाभूतमयीभिस्तु क्वचिद् अदिभिरिवाततम्। महाभूतमयी भी अनुचिन्त्रितं ब्रह्माण्डैः अनुचित्रितं यत् क्षुद्रमेघाभैः ब्रह्माण्डैः असंख्यैः यत् पुरा प्रोक्तं किं ब्रह्माण्डकोटिकोट्यौघः कोटिशः अनंत ब्रह्माण्डानां समूहाः तत्र स्थिताः सन्ति। तत्र अंकितैः क्षुद्रमेघाभैः मेघवत् यदाकाशे मेघाः सन्ति तद्वदेव ब्रह्माण्डैः अनुचित्रितं चिह्नितं लाञ्छितं वा। महाभूतमयीभिस्तु क्वचित् अदिभिरिवाततं क्वचित् तु पंचभिः महाभूतैः आततं। पंचमहाभूतमयी सृष्टिः तस्मिन् ब्रह्माण्डे वर्तते। क्वचित् अदिभिरिवाततं केवलं जलम् एव तावत् क्वचित् वर्तते। विप्रूढभिरिव वर्षाणां विततं वैष्णवं पदं। तो विप्रूढभिः वर्षायाः सीकरादिवत् येन वैष्णवं पदं व्याप्तं तादृशं जलमयी सृष्टिः तत्र वर्तते। क्व अनन्तारस्य पर्यन्तकुले अनन्तार अधिष्ठित पर्यन्तकुलसङ्कुले एवं विधा सृष्टिः वर्तते। महाभूतैः बीजितं भूतपवनैः क्वचित् तु दीप्तं महाभूतैः क्वचित् दीप्तं ज्योतिर्भिरयुतायुतैः अयुतायुतज्योतिभिः दीप्तं तत् यत् ये पर्यन्तकुलसङ्कुलं तस्मिन् कीदृशं वर्तते। क्वचित् ज्योतिभिरुद्दीपितं क्वचित् जलेन व्याप्तं क्वचित् इवकारेण तत्र यतोहि भूततन्मात्राणि तत्र सूक्ष्मरूपेण नीताः अतएव इवकारेण तत्र निर्वाहः। महाभूतैः क्वचित् दीप्तं ज्योतिभिरयुतायुतैः बीजितं भूतपवनैर्व्यजनोत्थैरिव क्वचित् अत्र इवकारः इवकारेण तत्र वस्तुतः एवं न भवति किन्तु पंचमहाभूतानां ये केवलम् अत्र उपमा एव दीयते। तत्र पंचमहाभूतानि सूक्ष्म अव्याकृतरूपेण तस्मिन् स्वस्व ये पर्यन्तकुलसङ्कुले निहितानि सन्ति अतएव एतासाम् उपमा दीयते। यत्र इवकारः तत्र उपमा एव तावत् भवति वस्तुतः तन्न भवति। बीजितं भूतपवनैर्व्यजनोत्थैरिव क्वचित् तु भूतपवनैः व्यजनेन व्यजनोत्थितैः पवनैः यदानीं तत्र शाखा इत्यादीनां चलनादिवत् तत्र तेन पवनं स्पर्शादिभ्यः वा तस्य लक्षणैः पवनं वायुः अनुमीयते वायुः उपस्थितिरनुमीयते। तद्वत् तत्रापि तेषु अनन्तकोटिब्रह्माण्डेषु एवमेव तत् वायुतत्त्वस्य स्थितिर्वर्तते। क्षुद्रावकाशसङ्काशैराकाशैः कोटिकोटिशः आकाशः अनेक कोटि आकाशः क्षुद्रावकाशसङ्काशे आकाशोऽवकाशः इति व्युत्पत्त्या क्षुद्रावकाशसङ्का क्षुद्र नाम तस्य सूक्ष्मरूपेण आकाशः तत्र स्थितः। तेन सङ्काशैः अवकाशसङ्काशैराकाशैः आकाशे इदानीं मन्ये आकाशानां यथा एतावता
चतुर्विधानां भूतानां वर्णनं जातं। तत्तद्भूतावच्छिन्न आकाश तत्तत् तेषु अवच्छिन्नस्य आकाशस्य भूतानामपि अनेककोटि संख्याकत्वात् आकाशस्य अपि अनन्तकोटिसंख्याकत्वं भवति। अन्यथा तु आकाशः एक एव। आकाशे यद् बहुवचनं वर्तते तत् यद्वा स्थूलाकाश सूक्ष्माकाश चित्ताकाश चिदाकाश महाकाश परमाकाश इत्यादि परमव्योम इत्यस्यापि पुरा उल्लेखः आसीत्। अनया तारतम्येन आकाशस्य पंचविध आकाशस्य विपेक्षया आकाशे बहुवचनम् उक्तम्। कोटिकोटिशः छिद्रितं विधाकारे अहंकारे सदा। तो आकाश पंचमहाभूतानां तत्र स्थितिः प्रोक्तं। तदनन्तरम् अहंकारैः विविधाकारैरहंकारैरहंकृतम्। विविधाकारे सात्विक राजक तामसिक वैकृतिक इत्यादि अहंकार भेदैः अहंकृतम्। अहमदभिर् अहम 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 महदभिश्च महदभिश्च कोटि कोटि विभागिभिः अंकितं विविधाकारैः तमोभिर्बहुलंकृतम्। अहंकारस्य कोटयः इदानीं उच्यन्ते। अमहद्भिः महत्तत्वं विना महदभिष्ट महत्तत्वम् आहत्य कोटि कोटि विभागिभिः अहंकारस्य केवलं वैकृतिकं सात्विकं वैकृतिकं तामसम् इति भेदा एव तावत् त्रिविधा एव भेदाः न भवन्ति, किन्तु कोटि कोटि विभागिनः भवन्ति। महत्तत्वं विना महत्तत्वम् आहत्य कोटि कोटि विभागिभिः अहंकारेण अहंकृतः। अंकितं विविधाकारे तमोभिर्बहुलंकृतम्। एतत् सर्वं महाव्योमे परमाकाशे तत्सर्वं अंकितं भवति। विविधाकारे तमोभिर्बहुलंकृतं। क्वचित् विविधसन्तापचलनैरयुतायुतैः रजोभिरञ्जितं। ये अहंकारः तामसेन अहंकारेण किं कृतं? तमोभिर्बहुलं कृतं। बहुलं कृतम् अर्थात अस्य हिंदी किं वर्तते? बहुविधा अंकितम्। अनेक प्रकार के तमो संकेत रहने के कारण वह तम बहुल है। कहीं कहीं अयुत उसके भी अनेक प्रकार के संताप से चलित होने वाले विषय एवं लघु रजोगुण से रंगा हुआ है। क्वचित विविध संताप चलनैरयुतायुतैः रजोभिरञ्जितं क्षुद्रैः विशदैः लघुभिः क्वचित् क्षुद्रैः क्वचित् विशदैः आकरैः क्वचित् लघुभिः लघुमानैः रजोभिः रञ्जितं भवति। किम्? अहंकारम् अहं तत्त्वम्। तो ये त्रिविधम् अहंकारः बहुलं कथं कृतं? तमोभिः अत्र बहुलं भवति। विविधाकारैः तमोभिर्बहुलं कृतं। बहुलं नाम अहंकारः त्रिविधः अहंकारः विविधाकारैरहंकारे अहंकृतं कोटि कोटि विभागिभिः। तो एकस्मिन् एव अहंकारे ये तामसं वैकृतिकं सात्विकम् इति द्विधा भेदः प्रसिद्धः, किन्तु बहु कथं कृतं? तत् एकैकस्य अहंकारस्य तत्तत् गुणसंसर्गेण महत्तत्वं विहाय महत्तत्वम् आहत्य कोटि कोटि विभागिनः भवन्ति। और तत्र तमोभिः रजोभिः और सात्विकैः अस्य कोटि कोटि विभागाः भवन्ति अहंकारस्य। त्रिविधैः षट् प्रकारैश्च द्विषट् प्रविभागिभिः चतुर्विंशति संभेदैः 30 अर्धद्वयोज्ज्वलैः षष्ठ षट्कसमाकीर्णैः कोटि कोटि विभागिभिः कालैरनैक सहस्रैः अयुतायुत संकुलैः। तो त्रिविधैः षट् प्रकारैः द्विषट्स्य हिन्द्यां किं किं वर्तते? 3 प्रकार वाले 6 प्रकार वाले षट ऋतु 3 प्रकार जाड़ा गर्मी वर्षा। अच्छा।
छह प्रकार वाले षट ऋतु, 12 प्रकार वाले महीने, 24 प्रकार वाले 30 के आधे अर्थात 15-15 रूप 2 पक्षों से वह उज्ज्वल है। चतुर्विंशति चतुर्विंशति संवेदैः त्रिंशदर्धद्वयोज्ज्वलैः। तो 15-15 2 पक्ष। षष्टिषट्कम् आहर्गणाः एकस्मिन् वर्षे 60-30 दिवसाः भवन्ति, दिनानि सन्ति। षष्टिषट्कसमाकीर्णैः कोटिकोटिविभागिभिः कालैरनेकसाहस्रैर्युतायुतसङ्कुलैः कीर्णं नियतिरूपेण नानानियमनात्मना कोटिकोटिसहस्रौघ कोटिकोटिगुणेन च शक्त्या। अच्छा, ये 24 श्लोक पर्यन्तम अस्यैव पंचमहाभूत भूतम आरभ्य और त्रिविधैः यस्य महाविभूति चक्रस्य वर्णनं कृतम्। त्रिविधैः किमस्ति? त्रिविधैः षट्प्रकारैश्च न द्विषट्क प्रविभागिभिः चतुर्विंशति संभेदैः त्रिंशदर्थद्वयोज्ज्वलैः षष्टिषट्क समाकीर्णैः कोटिकोटिविभागिभिः कालैरनेकसाहस्रैः अयुतायुतसङ्कुलैः कीर्णं नियतिरूपेण इत्थं रूपेण कालेन कीर्णं कथं कालः भगवतः या कालस्य नियामिका शक्तिः वर्तते, नियतिरूपिणी शक्तिः, नाना नियमनात्मना कोटिकोटिसहस्रौघ कोटिकोटिगुणेन च शक्त्या नानाविधः कारं मधुकोशनिभात्मना निष्यन्दमानतत्त्वौघस् स्वरूपं मधुविपुरुषा। तो ये कोटि कोटि गुणेन शक्तिभिः ताभिः शक्त्या तया शक्त्या नानाविधाकारया शक्त्या ता शक्ति कीदृशी मधुकोशनिभा। ये इयं वाव सरघा इति यत् आरण्यके वर्तते, आरण्यके अरुणसूक्ते इयं वाव सरघा तस्य सारघं मधुः इत्यादि सूक्ते यत् प्रोक्तं तत् मधुकोशनिभात्मना शक्त्या निष्यन्दमानतत्त्वौघ स्वरूप मधुविप्रुषा। यथा मधुकोश इत्यस्मात् मधुकोशात् सरघा इत्यस्मात् मधुविप्रुषाः मधोः बिन्दवः निस्सरन्ति, निस्यन्दनं भवति। तद्वत् शक्तिरूपी मधु तत्र सरघा इत्यस्मात् तत्त्वरूपिणी तत्त्वरूप मधोः विप्रुषा बिन्दवः निर्गच्छन्ति। कोटिकोटिसहस्रौघ नियुतायुतरूपया स्निग्धं क्वचिदिवात्यर्थं पुंसा क्वचिदिवास्तिकम्। तत्र कीदृशया शक्त्या कोटिकोटिसहस्रौघ नियुतायुतरूपया स्निग्धं क्वचिद् इव अत्यर्थं पुंसां क्वचिद् इवास्तिकं। क्वचित् तु स्निग्धं श्लक्ष्णं भवति, क्वचिद् इव अत्यर्थं पुंसा क्वचिद् इव आस्थितं, क्वचित् स्थिरं काठिन्यं प्राप्नोति, क्वचित् स्निग्धं। एवं रूपया शक्त्या शुक्लरक्तासिताकार कर्मकल्पितरूपिणा। पुनः कीदृश्या शुक्लरक्तसित कर्मकल्पितरूपिणी। ये त्रिविधं भवति कर्म। क्लिष्ट किं कर्म शुक्लकृष्णयतीनां गीतायां किं वर्तते? कर्मणां त्रिविधं कर्मणां फलं भवन्त्यत्यागिनां प्रीत्य न तु सन्यासिनां क्वचित्। क्लेशशास्त्रे भी वर्तते। शुक्ल इति शुक्लकर्म, रक्त इति मिश्रकर्म, असितः कृष्णकर्म। शुक्ल रक्त असिताकार कर्म कल्पितरूपिणा त्रिविधेन कर्मणा कर्मरूपिणा अनेकं
मशकाकीर्णो दुम्बर प्रतिमात्मना। तो यथा अनेक मशक, ये औदुम्बर औदुम्बर भवति, फिग् इति नामधेय आङ्ग्लभाषायां। तस्य तस्य कीटे, तस्य फलस्य अभ्यन्तरे बहवः कीटाः भवन्ति, मशकाः। अनेक मशकाकीर्ण औदुम्बर प्रतिमात्मना नानाजीवविभेदेन नानाफलविधाजुषा शुभा शुभोभयाकार वासना जटिलात्मना अनेक क्लेशकोशेन पुरुषेण आस्थितं क्वचित्। क्वचित् इवास्थितं, क्वचित् आस्थितं, क्वचित् स्निग्धं। तत्र स्निग्धम् इति एतावता प्रोक्तम्। इदानीं कथम् आस्थितं? स्निग्धं प्रोक्तं मधुविप्रुषा, मधुविप्रुषा स्निग्धम्। और क्वचित् औदुम्बरस्य शुक्ल मिश्र कृष्ण इति कर्मकल्पित रूपिणा औदुम्बरस्य फलस्य अभ्यन्तरवर्ती मशकेभ्यः यथा कीर्णम् औदुम्बरफलं भवति, तादृशेभ्यः नानाजीवविभेदेन नानाफलविधाजुषा शुभा उभयाकार वासना जटिलात्मना। ये शुभाशुभ वासनामयत्वम् अत्र कार्मिकं बलं भवति अस्माकं तन्त्रेषु। किन्तु अत्रापि यद्यपि तत्र ऊहा भिन्नं वर्तते, किन्तु आशयः एकसदृशम् एव। जटिलात्मना अनेक क्लेशकोशेन पुरुषेण आस्थितं क्वचित्। पुरा यत् प्रोक्तं षड्विंशतितमे श्लोके क्वचिदिव आस्थितं, तदास्थितं कथम्? एवम् आस्थितं पुरुषेण आस्थितं क्वचित्। निर्मलानंद संबोध महासत्ता मयेन च नित्यैर्मुक्तैर्निराबाधैः निर्मलानंद लक्षणैः साक्षात् पश्यद्भिरीशानं नारायणम् अनामयं दिव्या लक्ष्म्या समासीनं वर्ष षाड्गुण्य देहया। एतावता ये कर्मजा या गतयः सन्ति, क्लिष्ट अक्लिष्ट मिश्र शुक्ल क्लिष्टा क्लिष्ट मिश्र इत्यादि कर्मानुरूपं या काचन गतयः सन्ति, तासां रूपेण शुभ और अशुभ उभयविध वासनया जटिलात्मना ते अनेक क्लेशकोशेन, अनेक क्लेशानां कोशाः अर्थात् क्लेश विद्या स्मिता राग द्वेष अभिनिवेश इति क्लेशाः सन्ति। तेषां कोशेन पुरुषेण आस्थितं क्वचित्। पुरुषः भवति एभ्यः अपरामृष्टः पुरुषः भवति। तस्मिन् पुरुषे ये क्लेशकोशेन बद्धाः सन्ति ते तत्र आस्थिताः। आस्थितं क्वचित् निर्मलानंद सम्बोध महासत्तामयेन च नित्यैर्मुक्तैर्निराबाधैः निर्मलानंद लक्षणैः साक्षात् पश्यद्भिरीशानं नारायणमनामयं दिव्या लक्ष्म्या समासीनं पूर्ण षाड्गुण्यदेहया नित्योदितैर्नित्यतृप्तैरतिक्रान्तैस्तमो महत् आत्मभिः कोवितेनैव वरेण नियताङ्कितं षाड्गुण्य विग्रहैर्व्यूढैः पुरुषैः पुष्करैः आस्थितं जगदुत्पत्ति स्थिति संगृहीतकारिभिः इति व्याप्तवतीमेतां विभूतिं वैष्णवीं परां चित्रांबरधरां सम्यक् दधत् आत्मना। अस्य पूर्वं साक्षात् पश्यद्भिः इति पुरुषेण आस्थितं क्वचित् निर्मलानंद संदोह महासत्तामयेन च क्वचित् ये केषाञ्चित् एव ये भगवत्प्रपन्नाः सन्ति यद्वा गुरुणा प्रबोधिताः तेषामेव ये नित्यमुक्ताः नाम ये आत्मनः नित्यशुद्धमुक्तस्वभावं जानन्ति, गुरुमुखात् शास्त्राभ्यासात् महावाक्यदीक्षा इत्यादिभिः नित्यमुक्तैः निराबाधैः निर्मलानन्दलक्षणैः तादृशैः साक्षात् पश्यद्भिः ते किं कुर्वन्ति? तेभ्यः एवं अवलोक्यते। कीदृशम्? ईशानं नारायणम् अनामयम् ईशानं लक्ष्म्या समासीनं, लक्ष्म्या यद् किं वर्तते ध्यानमपि वर्तते, शान्ताकारं भुजगशयनम् इत्यादिवत्। तत्र विश्वाधारत्वं वर्तते, विश्वाधारं गगनसदृशम्। एतावता विश्वाधारं गगनसदृशम् इत्यस्यैव व्याख्यानं जातम्।
तो विश्वाधारम विश्वाधारत्वम ये शुद्धेतर विश्वस्य आधारम महाविभूति चक्रे एवं संपूर्णम किं भवति अधिष्ठितं भवति आहितं भवति। तो तत्र दिव्या लक्ष्म्या समासीनं पूर्ण षाड्गुण्यदेहया षाड्गुण्यदे पूर्ण षाड्गुण्यम् अत्र षाड्गुण्यम् इत्यस्य यत् पुरा षड्गुणानां किमासीत् वर्णनं बल बलक्रिया ऐश्वर्य ज्ञानम् अन्यदपि किमपि आसीत् बलक्रिया ज्ञान ऐश्वर्य तेजः तेजः येषां षड्गुणानां यद्वा षाड्गुण्य ये किं भवति सम्यक् ज्ञानम् ऐश्वर्यं यशसः श्रियः षण्णां भग इति षाड्गुण्यम् अपि षड्विधम् ऐश्वर्यं भवति तया युक्तया लक्ष्म्या देव्याः समासीनं नित्योदितैः नित्यतृप्तैः अतिक्रान्तैस्तमो महत्। तत्र नित्योदित नित्यतृप्त और नित्यतृप्तैः अतिक्रान्तैः तमो महत्। यत् नित्योदिताः भवति सदाशिव नित्योदिताः नित्यमनित्यशक्तिधाम सदाशिव तत्त्वं भवति और नित्यतृप्तिर्भवति शुद्ध विद्यायाम् ईश्वरे शुद्ध विद्यायां त्रिश्रेणां ब्रह्म विष्णु रुद्र त्रिश्रेणां शुद्ध विद्यायाम् अंतर्भावः। तत्र विष्णोर्भवति नित्यतृप्ति। तो नित्योदिताः नित्यतृप्ताः येभ्यः ये महान्तमः येभ्यः अतिक्रान्तः निर्गतः यतेभ्यः तमसा अतीतः तमसः परस्तात् यत् उच्यते तमसः परस्तात् धाता किं यमुदा जहार धाता पुरस्तात् यमुदा जहार शक्र पर विद्वान परिजय सदस्य तमेवं विद्वान अमृतम भवति। आत्मनि आत्मभिः शोभितेनैवं वरेण नियताङ्कितं षाड्गुण्य विग्रहैर्व्यूहैः पुरुषैः पुष्करीक्षणैः आस्थितं। ये पुनः आस्थितं क्वचिद इव आस्थितं क्वचिदिव आस्थितं अग्रे वक्ष्यति क्वचिद आस्थितम् इति क्वचिद आस्थितं क्वचिद स्निग्धं आस्थितम् इत्यस्य एतावता व्याख्यानं भवति। आस्थितं नाम आधार रूपेण जगदाधार रूपेण स्थितम् आसमन्तात् स्थितं जगदुत्पत्ति स्थिति संगृहीतिकारिभिः इति व्याप्तवतीमेतां विभूतिं वैष्णवीं परां। या परा विभूतिः वैष्णवी परा विभूतिः एतावता एतान् सर्वान् व्याप्नोति। चित्रांबरधरां सम्यक् चित्रांबरधरां अत्र चित्रांबर निभाम् इति समीचीनं भवति। चित्रांबरधरां यतु चित्राम् अम्बरं धारयति इति कश्चित् मूर्तं भवति इति तत्र तु पर्यन्त किं भवति पर्यन्तत्व अपरियन्तत्वं न सिद्ध्यति। अनन्तारम् अपर्यन्तं यत् प्रोक्तं तदत्र विसङ्गतं भवति। अतएव चित्रांबर निभाम् अम्बरे आकाशे व्योमनि यत् चित्राकृतिः ऋजु कुटिल इत्यादि चित्राणि भवन्ति अम्बरे तद्वत् चित्रांबरनिभां सम्यग् दधद आत्मानमात्मना स्वयं स्वसंविदाकारतया सृष्टिं स्वस्मिन् धारयति। संकल्पो वैष्णवो योऽयं मणीन् सूत्रमिवास्थितः। एतत् प्रोक्तं गीतासु सर्वं किं सूत्रे मणिगणा इव सर्वं मयिदं प्रोक्तं सूत्रे मणिगणा इव। सूत्रे मणिवत् स्थिताः तदनन्तारमव्यक्तं तद अनन्तारम् अनन्तारम् अनन्ता अराः यस्य अनन्तारम् अव्यक्तम् अव्यक्तम् अत्र व्यक्ता यत् महदादिभ्यः अतीतः महच्चक्रं सुदर्शनं भावितं स्मृतिमात्रेण
भावयत्यखिलागतिः। यदि स्मृतिमात्रेणापि अस्य भावना क्रियते तो तत्र भावयति अखिलागतिः, सर्वविधा गतिः, अस्य भावनया एव सर्वं सिद्ध्यति, सर्वस्य सर्वविधं भावितं भवति। भावितं स्मृतिमात्रेण, भावितं येन केनापि स्मृतिमात्रेण भावितं, तस्य अखिलागतिः भावितं स्यात्। भवितं वा, भवितं स्मृतिमात्रेण भावयत्यखिलागतिः। भवितं स्मृतिमात्रेण भू इत्यस्मिन् भवितं स्मृतिमात्रेण भवितं स्मृतिमात्रेण भावयत्यखिलागतिः। इदानीं महाविभूतिचक्रं निरूप्य संहृतिचक्रं व्याख्यायते। भवतां पार्श्वे ग्रन्थः वर्तते? अहिर्बुदन्य संहिता न वर्तते। अच्छा, नेत्रतन्त्रं वर्तते। नेत्रतन्त्रं वर्तते। अच्छा, अस्य किञ्चित् अवशिष्टं तं समाप्य जी पश्चात् भविष्यति। यो जिगीर्षामयो नित्यः संकल्पो वैष्णवः परः अनन्तारमपर्यन्तं तत्संहृतसुदर्शनम्। एतावता ये मन्ये स्थिरीकृत्य प्राधान्येन महाविभूतिचक्रं निरूपितं। तदनन्तरं जिगीर्षामयः नित्य, जिगीर्षा संहारमयः, जिगीर्षा हर्तुम् इच्छा, जिगीर्षा संहर्तुम् इच्छा, जिगीर्षा जिगीर्षामयः यः वैष्णवः परः संकल्पः अनन्तारः अपर्यन्तं तत्संहृति सुदर्शन, तस्य संहार सुदर्शन इति नाम भवति, संहृतिचक्रम्। जी। एक एव तु संकल्पो रूपैर्नानोपगीयते, अनन्तमपरिच्छेद्यम् अप्रमेयमनुपमम् अतरङ्गार्णवमाकारं मनभ्राम्बरसन्निभम् एकं तत्परं ब्रह्म, एकं तत्परमं ब्रह्म षाड्गुण्यस्तिमितं महत्। तो ये कीदृशं तत् संहृतिचक्रं संहारसुदर्शनं कीदृशं वर्तते? अनन्तम्, अनन्तः, अन्तरहितः, परिच्छेदवर्जः, अप्रमेयं प्रमात्रप्रमाण प्रमेयभेद विरहितः, अनुपमं, यदृशम् अन्यः यादृशं न भवति, उपमारहितः, अनुपमम् अतरङ्गार्णवमाकारं शान्तं तरङ्गादिवर्जितं यत् समुद्रसदृशम् अनभ्राम्बरसन्निभम्, अभ्र ये मेघादिरहितः आकाशः यथा भवति तथा भावाभावमयी तस्य शक्तिरेका न पायिनी। एकं तत्परमं ब्रह्म षाड्गुण्यस्तिमितं महत्। षाड्गुण्यस्तिमितं यस्मिन् षाड्गुण्यं यस्मिन् षड्गुणानां यत्र षाड्गुण्यं निर्मलं मह, एकान्तं परमं ब्रह्म षाड्गुण्यं निर्मलं सद्वितीयत्वा वर्जः एकान्तं परब्रह्म षाड्गुण्यं, यत्र पुरा बल इत्यादीनां षड्गुणानां वर्णनम् आगतं। षाड्गुण्यं निर्मलं मह, भावाभावमयी तस्य शक्तिरेका अनपायिनी। तस्य ईदृशस्य परब्रह्मणः भावाभावमयी एका शक्तिः वर्तते। ये भावाभावमयी इति पुरा यत् धेनुरूपेण स्याः वर्णनं जातम्। सैवाभावे तथा लक्ष्मी विनाशाय उपजायते जी। भवकाले नृणां सैव भोग स्वर्गापवर्गदा। जी जी जी। तद्धर्मिणी दिवा दिव्या ज्योत्स्नेव हिमदीधितेः तस्य सत्य संकल्प संकल्पो रूप व्याप्रियमाणता
स्थैमित्य स्थिति संकल्प स्थिमितम तत्सुदर्शन। तस्य परब्रह्मणः या शक्तिः एका शक्ति अनपायिनी अविनाभावभूता तद्धर्मधर्मिणी दिव्या तद्धर्मधर्मिणी यथा परब्रह्म तद्वद्ब्रह्म शक्तिरपि धर्म धर्म धर्मिणोः एकत्वपेक्षया ज्योत्स्नेव हिमदीधितेः यदा समुद्र चन्द्रमसः ज्योत्स्ना यथा भवति तथा दिव्या तस्य संकल्पस्य यत् संकल्पनं रूप व्याप्रियमाणता यत् रूप संकल्प रूप तस्य व्यापारः संकल्पस्य यत् संकल्पः भवति संकल्पः एकः सम्यक् कल्पनं संकल्पः भवति। स्थैमित्य तत् संकल्पः किं स्थैमित्य स्थिति संकल्प स्थिमितं तत् सुदर्शनम्। स्थैमित्यम् अत्र मन्ये संहार अस्तिमित संकल्प स्थिमितं तत् सुदर्शनम् तत् भवति सुदर्शनम् अर्थात संहार सुदर्शनम्। जी। प्रभवे चाप्यवे वापि स्थितौ वापि महामुने चलत्ता पूर्वकं यः संकल्पस्तत्र वर्तते चलनं नाम तच्चक्रं सुदर्शनमयं महत्। प्रभवे सृष्टिकाले आप्ये संहारे वापि स्थितौ इदानीं पालनक्रियायामपि चलत्ता पूर्वकं यस्य यः संकल्पः तत्र वर्तते संकल्पः चलत्ता पूर्वकं तस्य चलनपूर्वकं तत् संकल्पः भवति। चलनं नाम तच्चक्रं सुदर्शनमयं महत् तत् चलनं चक्रं सुदर्शनं भवति। जी। तस्य चक्रस्य त्रैविध्यम् ये सम्पूर्णं एतावता सुदर्शनचक्रस्यैव महात्म्यं वर्तते। जी। भेदास्त्रयोस्य विज्ञेयास्तन्त्रविज्ञानपारगै तत् सुदर्शनचक्रं कीदृशं त्रिविधं सृष्टिमयं तत्र समासव्यासलक्षणं नानाशक्तिसमाकीर्णं तच्चते कथितं पुरा। ये सृष्टिमयं चक्रं प्रोक्तं पुरा। संहारचक्रं समासव्यासलक्षणं तादृशसमासव्यासलक्षणं समासः व्यासः भवति पृथक् कृत्वा समासः भवति संक्षिप्य महासंहारचक्रं च समासव्यासलक्षणं तादृगे वात्रविज्ञेयं तच्चते दर्शितं पुरा। प्राक्तने अध्याये अस्मिन्नेव अध्याये आरम्भे तत्पूर्वं मया निरूपितम् इति भगवान् हरिभुत्या कथयति। जी। चक्रं तु स्थितिचक्रं तु तन्मध्ये यन्मध्ये समासव्यासलक्षणं स्थितिचक्रं यत् समासव्यासलक्षणं स्थितिचक्रं यत् प्रोक्तं ये महाविभूतिचक्रम् इति नाम्ना तत् वस्तुतः स्थितिचक्रम् एव आसीत्। यन्मध्ये समासव्यासलक्षणं तस्य वक्ष्यामि विस्तारं यत् प्रमाणतया स्थितं यथा एको नटो भावैर्नानारूपैर्विभज्यते तथा संकल्प एवैक ऐतैर्भेदैर्विभज्यते। यथा एकः नटः शैलूषः नानारूपैर्भावैर्विभज्यते स एव नटः कदाचित् किं भवति कदाचित् चौरः भवति कदाचित् स भटः राजभटः कदाचित् राजा कदाचित् तु एक एव नटः यं यं रूपं गृह्णाति तेन तेन भावेन सा रूपेण विभज्यते। तथा संकल्प एवैकः तैतैर्भैतैर्विभज्यते। तथा संकल्पः चक्र एव। संकल्प इति सुदर्शनचक्रस्य पर्यायः। एव एकः तैतैर्भेदैर्विभज्यते। एक एव सुदर्शनचक्रः तैतैः भेदेन कदाचित् सृष्टिचक्रं कदाचित् महाविभूतिचक्रं कदाचित् संहारचक्रं संहृतिचक्रं कदाचित् चलनचक्रम् एवं नानाविधैः चक्राकारेण स एव भगवान् सुदर्शनः स्वात्मानं नानारूपान् बिभर्ति। अर्थात्मक प्रमाण निरूपणं दशमोऽध्यायः। अच्छा श्वः यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुराः सुरगणा देवाय तस्मै नमः।
चलिए नेत्रतंत्रम पठ्यताम्। ओम जी धवलराजतचंद्रमध्ये निषण्णं भगवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं यमसुरवन्द्यं मंसुसंवादयन्तम् जी गलनमृतरसार्द्रं चन्द्रभग्न्यर्कनेत्रं स्वकरकलितपुत्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। अस्य पंचमोऽधिकारः। द्वारेशा नवरंद्रगा द्वारेशा नवरन्ध्रगा हृदयगो वास्तुर्गणेशो वास्तुर्गणेशो मनः शब्दात्या शब्दाद्या गुरवः गुरवः समीरदशकम् समीरदशकं त्वाधारशक्त्यात्मकं चिद्देवो चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावली निर्लोकेशः करणानि यस्य महिमा तं नेत्रनाथं स्तुमः। अविषिञ्चति भुक्तिमुक्तये महतो यत्स्वपुः स्ववपुः परिश्रुतैः परमामृतनिर्झरैरिदं शिवयोर्नेत्रम् उपास्महे परम्। न इदानीं वेद्यादि अस्य होमः दीक्षा तु जाता। जी यागमण्डपे प्रवेशः अद्य कथा कः तृतीयम् आसीत् पंचमो पञ्चमः पंचमो। पठ्यताम्। अभिषेकं प्रवक्ष्यामि यथा यस्येह दीयते अष्टभिः कलशैर्देयः आचार्यस्य विधानतः ते च विद्येश्वरः प्रोक्ता समुद्राश्च सगर्भगा पञ्चभिर्भूतसङ्ख्यैर्वा त्रिभिर्वा तत्त्वरूपकैः आत्मविद्या शिवाख्यैस्तु एकेनापि शिवात्मनः अधिकारार्थम् आचार्ये साधके सिद्धिकामतः अभिषिक्तो यनुज्ञातः प्रकुर्यान् मन्त्रसाधनम्। द्विविधं भवति। एकस्तु जी अधिकारार्थं भवति, जी अपरः मन्त्रसाधनार्थं भवति। तो यस्य जी यादृशः अधिकारः स्यात् तदनन्तरं मन्त्रसाधनं कुर्यात्। जी मन्त्रसाधनं पुरश्चर्यायाः अनन्तरम् अभिषेकः कुर्यात्। जी मन्त्रसाधनायाः अनन्तरं पुनः अधिकारार्थं क्रियते, ततः प्राक् मन्त्रसाधनार्थं क्रियते। जी अग्रे अभिषिक्तो यनुज्ञातः प्रकुर्यान् मन्त्रसाधनम् तद्व्रतस्तत्समाचारस्तद्भक्तस्तत्परायणः पवित्राहारनिरतो लघ्वाशी संयतेन्द्रियः एकान्ते पुण्यक्षेत्रे तु तीर्थायतनगोचरे सर्वसंयोगोज्जितं मनः साधको जपमारभेत्। तो यह लक्ष्य जी लक्ष्य लक्ष्यमेकं जपेन्मन्त्री पूर्वसेवा समन्वितः तेन सामान्यकर्माणि सिद्ध्यन्ते लक्ष्यमेकं जपेत् साधकस्य मन्त्री तु लक्ष्यमेकं जपेत् मन्त्री। पूर्वसेवा समन्वितः अच्छा तेन सामान्यकर्माणि सिद्ध्यन्ते साधकस्य तु। अच्छा, पूर्व सेवा इत्यस्य ये अस्य व्याख्यानं उद्योतम् पठ्यताम्। पूर्वसेवां च मीनोदयात् प्रभृत्यधिक विश्रान्त्या जपः कार्य इति। श्रीस्वच्छन्दे अस्ति तथा जपात् दशमांशेन उत्तमादिद्रव्यैर्होमः इति। सामान्यकर्माणि वश्याकर्षणादीनि किंच भौमिं सिद्धिमवाप्नोति 10 लक्ष जपेन तु आन्तरिक्षिं च लभते 1,50,000 दिव्यां सिद्धिमवाप्नोति साधको नात्र संशयः। तथा कोटिकृते जप्यः ऐश्वर्यं सिद्धिमाप्नुयात्
व्यापकस्तु शिवो भूत्वा निग्रहानुग्रहक्षमः यथेच्छं कुरुते सर्वं धारयेत् संहरेत् वृषं सर्वगः एक सर्वकर्ता लक्ष च। पर्यन्तं तु साधारणं जप पुरश्चर्यं। जी 10 लक्षेण अन्तरिक्षचरः भवति, जी 50 लक्षेण 50 ध्रुवम् दिव्यां सिद्धिमवाप्नोति साधको नात्र संशयः। दिव्यां सिद्धिम् अवाप्नोति, अणिमादि ऐश्वर्यं प्राप्नोति। कोटि जी लक्ष जपेन ऐश्वर्य भावं प्राप्नोति। स निग्रहानुग्रह क्षमः, अर्थात जगत सृष्टि स्थिति लय तिरोधान पंचकृत्य कारित्वं तस्य सिद्ध्यति। जी अग्रे अस्य अधिकारस्य समाप्तिः। अग्रिम अधिकार षष्ठोऽधिकार व्याध्यादि दौर्गत्यजरादि दोषभूताश शान्तिं परमामृतैर्यत् अर्चाहुति ध्यान जपादि सिञ्चत करोति तन्नौमि हरोर्ध्वनेत्रम्। पूर्वपटलादिगतार्थानुवादेन अन्यदेवतारयितुं श्रीदेव्युवाच अन्यदेव अन्यदेवतारयितुम् एतावता यत् पूर्वपटलेषु यत् प्रोक्तं तस्मात् भिन्नं किञ्चित् नूतनम् अवतारयितुं देव्युवाच। जी श्रुतो मया महादेव मृत्युजित् सिद्धिमोक्षदः अधुना श्रोतुमिच्छामि सिद्धित्रयसमन्वितम् अमृतेशं महात्मानं सर्वप्राणिषु जीवितं यथा सिद्धिप्रदं लोके मानवानां हितङ्करम् पूर्वोक्त दुष्टशमनम् अपमृत्युविनाशनम् आप्यायनं शरीरस्य शान्तिपुष्टिप्रदं शुभम्। एवं पृष्टः श्री भगवान उवाच श्रूयतां सम्प्रवक्ष्यामि रहस्यं परमाद्भुतं यथा तरन्ति मनुजा दुःखोदधिपरिप्लुतः अपमृत्युशताक्रान्ता जना दारिद्र्यसंयुतः आदिव्याधिभयोद्विग्नः पापौघैर्विनिष्पीडिता मुच्यन्ते च यथा सर्वे पूर्वोक्तैर्दारुणैः प्रिये त्रिविधं तदुपायं तु स्थूलं सूक्ष्मं परं च तत्। स्थूलं तु यजनं होमो जपो ध्यानं समुद्रकं यन्त्राणि मोहनादीनि मन्त्रराट् कुरुते वृषम् सूक्ष्मं चक्रादियोगेन कलानाड्युदयेन च परं सर्वात्मकं चैव मोक्षदं मृत्युजित् भवेत्। तत्र स्थूलोपायं वक्तुम् उपक्रमते। यदा मृत्युवशाघ्रातः कालेन कलितः प्रिये दृष्टस्तत्प्रतिघातार्थममृतेशं यजेत्तदा सर्वश्वेतोपचारेण पूर्वोक्तविधिना ततः यस्य नाम समुद्दिश्य पूजयेन मृत्युजित् विभुम् सर्वश्वेतोपचारः स्पष्टं न वा? सर्वश्वेतोपचार तत्र गन्ध पुष्प धूप दीप नैवेद्य सर्वाणि शुक्लवर्णानि भवन्ति। शुक्लवर्णानि ठीक जी सर्वशुक्लोपचार दुग्धं क्षीरेण अर्चनादिकं क्रियते तत् सर्वशुक्लोपचारः। जी सर्वशुक्ल मृत्यु जी जी
रुत्तरते शीघ्रं सत्यं मेनानृतं वचः सितशर्करया युक्तैर्घृतक्षीरप्लुतैस्तिलैः पुण्यदार्विन्दने बन्धौ कुण्डे वृत्ते त्रिमेखले महारक्षाविधानेन जुह्याद्यस्य नामतः महाशान्तिर्भवेत् क्षिप्रं गतस्यापि यमक्षयम् अथवा शर्करायुक्तपयसा केवलेन तु होमान् मृत्युं जयेत् शीघ्रं मृत्युजिन्नात्र संशयः सुगन्धिघृतहोमेन क्षीरवृक्षमयेन नामोल्लेख पूर्वकम संकल्पेन जी देश कालो संकीर्त्य ये पराधिकारः या दीक्षा भवति साधिकारा दीक्षा यत् प्रोक्तं तत् परेषां कृते अपि तेन कर्तुं शक्यते जी यस्य नाम्ना होमादिकं करोति स मृत्युं जयति मृत्युं तरति यद्वा अन्यत्र अलाभेपि वैकल्पिकम् एतत् केवलं क्षीरेण शर्करायुक्तेन दुग्धेन यदि होमः क्रियते तर्हि अपि तस्य व्याधयः नश्यन्ति आरोग्यं प्राप्नुते जी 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 स्वयं यदि रुग्णः स्वयं स्वात्मने कर्तुं न शक्नोति शक्नोति वा पश्यतु अग्रे पठ्यताम् क्षीरवृक्ष समिद्धो क्षीरवृक्ष मदार अर्घ इत्यादि क्षीरवृक्ष समिधो माज्वरं नाशयते क्षणात् तिलतण्डुलमाक्षीकमाज्य क्षीरसमन्वितम् एष पंचामृतो आज्य क्षीरसमन्वित माक्षिकं मधु जी एष पंचामृतो होमः सर्वदुष्टनिवर्हणः गुग्गुलोर्गुलिकाभिश्च त्यक्ताभिश्चणमात्रया होमात् पुष्टिर्भवत्याशुः क्षीणदेहस्य सुव्रते यस्या यदा व्याधिशताकीर्णो यवलो दृश्यते नरः तदास्य सम्पुटीकृत्य नाम जप्त्वा विमुच्यते यं यं मन्त्रं जपेत् विद्वान् अमृतेशेन सम्पुटम् तस्य सिद्धयति स क्षिप्रं भाग्यहीनोऽपि यो भवेत् यं यं मंत्रम न गायत्र्यादि मंत्रम त्र्यंबकम जी इत्यादि मंत्राणामपि पुरा यत् मंत्रम प्रोक्तम जी और जो अमृत बीजम और सह इति जी यनेन यम कम यनेन संपुटितं यम मंत्रम जपति स च क्षिप्रम फलवान् भवति किन्तु कदान्य जपति यदानीं पूर्वम् अस्य पुरस्चरणं कृतं स्यात् जी एतत् प्रासंगिकम् उक्त्वा प्रकृतम् आह क्षीणगात्रस्य देवेशी भेषजं मन्त्रसम्पुटम् दीयते तत्क्षणात् देवी सपुष्टिं लभते बली हरितपद्ममध्यगं जीवं चन्द्रमण्डलमध्यगम् साध्यर्णरोधितं कृत्वा मृत्योरुत्तरते भृतम् साध्यर्णरोधितं कृत्वा ध्यायेत् देहे तु योगवित् तात्यर्णं साध्यर्ण साध्यर्णं साध्यनामाक्षरम् साध्यर्ण साध्यर्ण साध्यनामाक्षरम् अक्षरेण पुटितं साध्यर्णै सविसर्ग सकार होम बीज प्रणवैर जीव निकटात् साध्यर्ण सविसर्ग सकार होम बीज प्रणवैर जीव निकटात् क्रमात् क्रमं बहिर्निःसृतैः रोधितम् रोदितं पुटितं आदौ मृत्युंजय मंत्रमुक्त्वा तदनन्तरं नाम
नाम यह मंत्र इत्यादिकं प्रोक्ता तदनन्तरं विलोमेन सहजोम ओम जी इत्यनेन पुटितं तेन होमेन किं भवति जी साध्यरण साध्यर्णरोधितं कृत्वा ध्याये देहे तु योगवित् सर्वव्याधि विनिर्मुक्तः स भवेन्नात्र संशयः। क्षीरोदपद्ममध्यस्थममृतोर्मिभिराकुलम् ऊर्ध्वाधः शशिरुद्धं तु साध्यर्णैः सम्पुटीकृतम् ध्यायते सुप्रहृष्टात्मा सुप्रहृष्टात्मः आत्मनोऽपि परस्य वा स बाह्याभ्यन्तरं शुभ्रं सुधापूरितविग्रहम् अनुद्विग्नमनायासं सर्वरोगैः प्रमुच्यते रोचना कुङ्कुमेनैव क्षीरेण च समन्वितः स्थितपद्मे अष्टपत्रे तु मध्ये साध्यर्णरोधितः सर्वव्याधिसमाक्रान्तः चन्द्रमण्डलवेष्टितः चतुष्कोणपुराक्रान्तो वज्रलाञ्छितः मुच्यते नात्र सन्देहः सर्वव्याधिनिपीडनात्। चतुष्कोणे पृथिव्याः चतुष्कोणं भवति तत्र जी वज्रलाञ्छनं कृत्वा तदनन्तरं तस्य अभ्यन्तरे एनं मन्त्रं ध्यायमानः चन्द्रबिम्बं ध्यात्वा व्याधिमुक्तः भवति। जी अग्रे षोडशारे महाचक्रे षोडश स्वरभूषिते आद्यन्तमन्तयोगेन मध्ये नाम समालिखेत् जीवान्तः शान्तमध्यस्थं वर्णान्तेनाभिरक्षितम् प्रत्यर्णममृतेशेन सम्पुटित्वा तु सर्वतः मध्ये दलेषु सर्वेषु शशिमण्डलमध्यगम् बाह्ये तु द्विगुणं पदमं कादिशान्तक्रमेण तु पूर्ववत्तु लिखेन् मन्त्री प्रति साध्यर्णरोधितं वर्णं तदन्तः साध्यस्य नाम बाह्ये अर्कमण्डलम् पुरन्दरपुरेणाधः समन्तात् परिवारयेत् स्थितचन्दनसंयुक्तं रोचनाक्षीरयोगतः लिखित्वा मन्त्रराजं तु कर्पूररक्षोधूसरम् महारक्षाविधानं तु पुष्टसौभाग्यदायकम् एतच्चक्रं महादेवी सत्पुष्पैः प्रपूजयेत् सर्वश्वेतोपचारेण मधुमध्ये निधापयेत् अनेनैव विधानेन सप्ताहान् मृत्युजित् भवेत् राजरक्षाविधानं तु भूभृतां तु प्रकाशयेत् संग्रामे वरदम्। एतावता मन्त्रः चतुष्कोणं लिखित्वा तस्य मध्ये वज्रलाञ्छनं कृत्वा साध्यनामं लिखित्वा तस्य उपरि षोडशदलं तदनन्तरम् अष्टारं तदनन्तरं तस्य अग्रे किं भवति भूपुरम् इन्द्रदलं तस्मिन् सस्वराणां मात्रसाध्य अक्षराणां नाम इत्यादिकं लिखित्वा तस्य सर्वशतोपचारेण अर्चनां कृत्वा सः स्वस्थः भवति। तदनन्तरं राजरक्षा भविष्यति। राजरक्षा श्वः करिष्यामः। जी द्वारेशानवरन्द्रकारदय वास्तुर्गणेशो मनः शब्दाद्या गुरवः समीरदशकं स्वाधारशक्त्यात्मकः चिद्देवोऽथ विमर्शशक्तिसहितः षाड्गुण्यमङ्गावलिः लोके सकरणानि यस्य महिमा तं नेत्रनाथं स्तुमः। प्रणम्यन्ते स्वामी।